नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। सत्रादितस्त्वमथ लुब्धवदर्कलब्धं दिव्यं समन्तकमणिं भगवन्नयाचीः। तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयिरतां छलतो विवोढुम्। अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम्। अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान्। शशंसुः सत्राजित् गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका। ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूकपि गुहाम्। भवन्तमवितर्कयन्नतिवया स्वयं जाम्बवान् मुकुन्द शरणं हि मां क इह रोधुमित्यालपन्। विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यधितभक्तचूडामणिः। बुद्ध्वाथा तेन दत्तां नवरमणीं वरमणिं च परिगृह्णन् अनुगृह्णन्नमुमागाः सपदि च सत्राजिते मणिं प्रादाः। तदनु स खलु व्रीला लोलो विलोल विलोचना दुहितरमहो धीमान् भामां गिरैव परार्पिताम्। अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यै वादात्मणिं गहनाशयः। व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते। हि गान्धिनेय कृतवर्म गिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार। शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा द्रुतं शतधनुं समहर्षयस्तां। रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षतधार्तराष्ट्रम्। अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम्। अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति। भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव कापथमति कथमीश जात। विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव। यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य। तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामा कुचां तरशयः पवनेशपायाः। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहं। पार्थप्रीत्यै पुनरपि मना गास्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधायागतो भूः। भद्रां भद्रां भवदवरजां कौरवेणार्थ्यमानां। त्वद्वाचा ताम् अहृतकुहनामस्करी शक्रसूनुः। तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां काळिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः। भ्रातृत्रस्तां प्रणयविवशा देवपैतृष्वसेयी राज्ञा मध्ये सपदि जहृषे मित्रविन्दामवन्ती। सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्तापि च वृषभरान् सप्तमूर्तिर्निमेषा। भद्रां नाम प्रददुरथते देवसन्तर्दनाद्याः तत्सोदर्या वरद भवत सापि पैतृष्वसेही। पार्थाध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शपरमवृथाः लक्ष्मणामद्रकन्या। अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथ त्वं सुरपतिगिरा भौमदुश्चेष्टितानि। स्मृता यातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामाम् उपवनमिवारातिभवनं विबिन्धन् दुर्गाणि त्रुटितपृथुना शोणितरसैः पुरं तावत् प्राग्ज्योतिषम् अकुरथा शोणितपुरम्। मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवता। चतुर्दन्तैर्दन्ता वलपतिभिरिन्धानसमरं रथाङ्गेन छित्त्वा नरकमकरोस्तीर्णनरकम्। स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजञ्चैकं दत्त्वा प्रजिगयिथ नागान्निजपुरीं। खलेनाबद्धानां स्वगतमनसां 16 पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलं। भौमापाहृतकुण्डलं तददितेः दातुं प्रयातो दिवं शक्राध्यैर्महितः समं दयितया द्युस्त्रीषु दत्तह्रिया। हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृथाः। कल्पद्रुं सत्यभामा भवनभुवि सृजन् द्वष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुः लालयन् खेलिभेदैः। आश्चर्या नारदालोकितविविधगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। प्रद्युम्नो रुक्मिणेयः स खलु तव कला शम्बरेणाहृतस्तं हत्वा रत्या सहाप्तो निजपुरमहरत् रुक्मिकन्यां च धन्या। तत्पुत्रोऽथानिरुद्धो गुणनिधिरवहत् रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधिमुसलिना रुक्म्यपि द्यूतवैरात्। बाणस्य स बलिसुतस्य सहस्रबाहोः माहेश्वरस्य महिता दुहिता किलोषा। त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहातुराभूत्। योगिन्यतीव कुशला खलु चित्रलेखा। तस्या सखी विलिखति तरुणानशेषान्। तत्रानिरुद्धमुषया विदितं निशाया आनेष्टयोगबलतो भवतो निकेतात्। कन्यापुरे दयितया सुखमारमन्तं चैनं कथञ्चन बबन्धुषि शर्वबन्धौ। श्रीनारदोक्ततदुदन्तदुरन्तरोषैः त्वं तस्य शोणितपुरं यधुभिर्न्यरुन्धाः। पुरीपालशैल प्रियदुहितृनाथोऽस्य भगवान् समं भूतव्रातैः यदुबलमशङ्कं निरुरुधे। महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहप्रद्युम्नेन त्वमपि पुरहन्त्रा जघटिषे। निरुद्धाशेषास्त्रे मुमुहुषितवास्त्रेण गिरिशे धृता भूता भीताः प्रमथकुलवीरा प्रमथिताः। परास्कन्दत्स्कन्दः कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बलेनाशु बिभिदे। चापानां पञ्चशत्या प्रसभमुपगते छिन्नचापेथ बाणे व्यर्थे याते समेतो ज्वरपतिरशनैरज्वरी त्वज्वरेण। ज्ञानी स्तुत्वा तदत्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोऽन्तर्ज्ञानवन्तोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः। बाणं नानायुधोग्रं पुनरभिपतितं दर्पदोषाद्वितन्वन् निर्लूनाशेषदोषं सपदि बुबुधुषा शङ्करेणोपगीतः। तद्वाचाशिष्टबाहो द्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तद्दत्तमानो निजपुरमगमः सानिरुद्धः सहोषः। मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाने निलसखं विधिं वत्सस्ते गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते। द्विजरुषा कृकलासवपुर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। रामेथ गोकुलगते प्रमदा प्रसक्ते भूतानुपेत यमुना दमने मदान्धे स्वैरं समारमति सेवकवादमूढो धूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः। नारायणो हमवती न इहास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायां। दूतोऽथ यातवति यादव सैनिकैस्त्वं यातो ददर्शि तव किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलं। कालायसं निजसुदर्शनमस्यतोऽस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कर्तितममर्धित चास्य सेना तन्मित्रकाशिपशिरोऽपि चकर्थ काश्यां। जाल्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुज्यमेव भवदैक्यधिया गतोऽभूत्। को नाम कस्य सुकृतं कथमित्यवेयात्। काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः। कृत्यानलं कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत्। तालप्रमाणचरणामखिलं दहन्ति कृत्या विलोक्य चकितैः कथितोऽपि पौरैः। द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमाशु विससर्जितकालचक्रम्। अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हाहेति विद्रुतवती खलु घोरकृत्या। रोषासु दक्षिणमदक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमधाक्षीत्। स खलु विविधो रक्षो घाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा खलतां गतः। नरकसचिवो देश क्लेशं सृजन्नगरान्तिके झटिति हलिना युद्धन्नद्धा पपाततलाहतः। साम्भं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थी कुरुणा यातस्त्वद्वाक्यरोषो धृतकरिनगरो मोचयामास रामः। ते घात्या पाण्डवेयै इति यदुपृथुना नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। क्वचिदथ तपनोपरागकाले पुरि निदधत्कृतवर्म कामसूनो यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यं। बहुतरजनताहिताय तत्र त्वमपि पुनर्विनिमज्य तीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलथा कुरु पाण्डवादिमित्रैः। तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवदाहृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः। तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुपगम्य मानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूसरसं त्वमन्वयासीः। सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचे न्यलैषीः। रिपुजनकलहैः पुनः पुनर्मे समुपगतैरियते विलम्बनाभूत् इति कृतपरिरम्भणे त्वयि द्राक् अतिविवशा खलु राधिका निलिल्ये। अपगतविरहव्यथास्तदा ताः रहसि विधाय ददाथ तत्त्वबोधम् परमसुखच्चिदात्मकोऽहमात्मेति उदयतु वस्फुटमेव चेतसीति। सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुतः परं तु तासां परमसुखैक्यमही भवद्विचिन्ता। मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि पृच्छमानैः त्वयि सति किमिदं शुभान्तरैरिति उरुहसितैरपि याजितस्तदासौ। सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः। यदुजनमहितास्त्रिमासमात्रं भवदनुषङ्गरसं पुरेव भेजुः। व्यपगमसमये समेत्य राधा दृढमुपगूह्य निरीक्ष्य वीतखेदाम्। प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। ततो मगधभूभृत चिरनिरोधसङ्क्लेशितं शताष्टकयुतायुत द्वितयमीश भूमिभृता अनाथ शरणायते कमपि पूरुषं प्राहिणोत् अयाचत समागध क्षपणमेव किं भूयसा इयासुरभिमागधं। तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमात् उभयकार्यपर्याकुलः विरुद्धजहिनोध्वरात् उभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेथ यौधिष्ठिरी। अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्मही भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन् अहह भक्तदासायितं भवन्तमयि मागधे प्रहितवान् स भीमार्जुनम्। गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो ययाच समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष सवजिष्णुना त्वमपि राजयुद्ध्वा स्थितः। अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरसः पवनजेन निष्पाटितं विमुञ्च नृपतीन्मुदा समनुगृह्य भक्तिं परा दिदेशितगतस्पृहान् अपि च धर्मगुप्तै भुवः प्रचकृषि युधिष्ठिरे। तदनुराजसूयाध्वरं प्रसन्नभृतकीभवत् सकलराजकव्याकुलं त्वमप्ययि जगत्पते द्विजपदावनेजादिकं चकर्थ किमु कथ्यते नृपवरस्य भाग्योन्नतिः। ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देव वा गनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ। ततः सपदि चेदिपो मुनिनृपेषु तिष्ठस्त्वहो सभाजयति कोचढ पशुपदुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् उदापतदुदायुध समपतन्नमुं पाण्डवाः। निवार्य निजपक्षगान् अभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरो धनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकता अधृतयोगिनां दुर्लभा। ततः समुहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनो। धुतमना सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत्। तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुज्जृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि मामामयात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानं विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पुरीमभ्यभाक्षीत्। प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटै न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः। तावत्त्वं रामशाली त्वरितमुपगत खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्धाः स च किल गदया शार्गमभ्रंशयत्ते। माया तातं व्यहंसीत् अपि तव पुरतः तत्त्वयापि क्षणार्धं न्याज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेधीत्। क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मंशुसाल्वेऽपि चक्रे नोत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन्नभ्यमुञ्चद्गदां ते। कौमोदक्याहतोऽसौ अपि सुकृतनिधिः चैद्यवत्प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसा मोक्षणार्थोऽवतारः। त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृथाः चेलमालामनन्ता। अन्नान्तप्रापशर्वां शजमुनिचकित द्रौपदी चिन्तितोऽथ प्राप्तशाकानमश्नन् मुनिगणमकृथाः तृप्तिमन्तं वनान्ते। युद्धोद्योगेऽथ मन्त्रे मिलति सति वृत फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो द्यौत्यकृत् पाण्डवार्थं। भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरी शोभयित्वा गतो भूः। जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा। को वध्यः कोऽत्र हन्ता तदिह वधभियं प्रोज्यमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपम्। भक्तो तं सेतभीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दन्त्ययुतसमधिकं प्राप्तसादे च पार्थे। निःशस्त्रत्वत्प्रतिज्ञा विजहादरिवरं धारयन् क्रोधशाली माधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदादपागाः। युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्या धत्तचक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजं। नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रापि पार्थं किमिव नहि भवान् पाण्डवानाम् अकार्षीत्। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूत क्षयकृदतसुतं त्वत्पदे कल्पयित्वा यज्ञघ्नं बल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्षयातः पुरीं ते। संसुप्तद्रौपदेय क्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे। उच्छित्यै पाण्डवानां पुनरपि च विशत् उत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वं। धर्मौघं धर्मसूनो अभिदददखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्याथाश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। कुचेलनाम भवतः सतीर्थ्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमे। समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे भतवृत्तिलब्धये रमापतिः किं न सखा निषेव्यते। इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्सुमानोऽपि धने मदावहे। तदा त्वदालोकनकौतुकाद्ययौ वहन् पठान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः। प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथय पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने। त्रपाजुषोऽस्मात् पृथुकम्बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते। भक्तेषु भक्तेन समानितस्त्वया पुरे वसन्नेकनिशा महासुखं बत परेद्युद्रविणं विना ययौ विचित्ररूपस्तव खल्वनुग्रहः। यदि ह्ययाचिष्य मदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधी पुनः प्रमादपश्यन्मणिदीप्रमालयम्। किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभां सखी परीता मणिहेमभूषिता बुबोध च त्वत्करुणा महाद्भुता। सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो। मरुत्पुराधीश हरस्व मे गदान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। प्रागेवाचार्यपुत्रा हृति निशमनया स्वीयषट्सूनुवीक्षां काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यते नार्चितस्त्वं धातुशापाधिरण्यान्वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथाः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्त्वमनुग्रहीतु कामो मिथिलां प्रापित तापसैः समेतः। गच्छन् विमूर्तिरुभयो युगपन्निकेतम् एकेन भूरि विभवै विहितोपचारः अन्येन तद्दिनभृतैश्च फलौदनाद्यैः तुल्यं प्रसेदित ददाथ च मुक्तिमाभ्याम्। भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः। जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपद प्रेक्षणे नेति मन्ये। नष्टाष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामारपार्थः। मैत्र्या तत्रोषितोऽसौ नवमसृतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्षे कृशानुम्। मानी सत्त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे। याम्यामैन्द्रीं तथान्याः सुरवरनगरीर्विद्यया साध्य सद्यो मोघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रतीची दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमथो चक्रधाम्ना निरुन्धन्। चक्रांशुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते। तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलद श्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथ क्षेमरूपम्। युवा मामेव द्वाभधिकविवृतान् तर्हि ततया विभिन्नौ सन्द्रष्टुं स्वयमहमहार्षं द्विजसुतान् नयेतं द्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषा। एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैरतुलविहृतिभिर्प्रीणयन्नेण नेत्राः भूभारक्षेपदम्भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं विलासीः। प्रायेण द्वारवत्याम् अवृतदयितदा नारदस्त्वद्वसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमानुद्धवस्तत्त्व एव प्राप्तो विज्ञानसारं सकिल जनहिता याधुनास्ते बदर्याम्। सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैरश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्त्वं विश्वातिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। सत्त्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। सत्त्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। नारायण अखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्द। रमा जाने जाने तदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युतिकथा। सद्यःप्रसादरुषितान् विधिशङ्करादीन् केचिद्विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति भत कष्टमदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन्। शकुनिजसतु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेशगिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु। तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरच्छित्त्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वव्रे भवति विमुखानां क्व शुभधीः। मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोऽथ रुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः। तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तमुद्वीक्ष्य शर्वं दूरादेवाग्रतस्त्वं पटुवटु वपुषा तस्तिषे दानवाय। भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ। इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव। भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन्नधिकसत्त्वतां वेदितुम् अयं पुनरनादरात् उदितरुद्धरोषे विधौ हरेऽपि च जिहिंसिषौ गिरिजया धृते त्वामगात्। सुप्तं भ्रमाङ्कभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुधोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः। निश्चित्यते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरादधिरे विमोक्षं त्वामेव मच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। वृकभृगुमुनिमोहिन्यम्बरीषादिवृत्तेषु अयि तव हि महत्त्वं सर्वशर्वादिजैत्रं स्थितमिह परमात्मन् निष्कलार्वागभिन्नं किमपि यदवभातं तद्दिरूपं तवैव। मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे। तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकार चेष्टादिकञ्च तव शङ्करनाम्नि मूर्तौ। तं च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुन प्रमाणम्। श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाति त्वन्निष्ठमेव स हि नाम सहस्रकादि व्याख्यद्भवस्तुतिपरश्च गतिं गतोऽन्ते। मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रस्याधौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलुक्त्वा त्वामेव तत्र सकलं निजगादनान्यं। समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते। त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः। यद्ब्राह्मकल्प इह भागवतद्वितीय स्कन्धोदितं वपुरनावृतमीश धात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे। यस्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीय भक्त्या। व्यासो हि तेन कृतवानधिकारी हेतोः स्कान्धादिकेषु तव हानिवचोऽर्थवादैः। भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगतयः खलु रोचनार्थाः। स्कान्धादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्यपशिक्षणाध्याः। यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव। व्यासोक्तिसारमय भागवतोपगीत क्लेशान् विधूय कुरु भक्तिभरं परात्मन्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीकृष्ण त्वत्पदोपासनमभयतमं बद्धमित्यार्थदृष्टेः मर्तस्यार्तस्य मन्ये व्यपसरति भयं तेन सर्वात्मनैव। यत्तावत्त्वत्प्रणीता निह भजनविधीन् आस्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचेत् देवदेवाखिलात्मन्। भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि। जात्यापीह श्वपाक त्वयि निहितमनः कर्मवागीन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदाद्विप्रवर्यः। भीतिर्नाम द्वितीयात् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्या। माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तं त्वां भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्यां। भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाध्ये पुण्यभाजां श्रिय इति जगति श्रीमतां सङ्गमेन। त्वत्सङ्गो देव भूयात् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा। श्रेयो मार्गेषु भक्तावधिकबहुमतिर्जन्मकर्माणि भूयो गायन् क्षेमाणि नामान्यपि तदुभयतः प्रद्रुतं प्रद्रुतात्मा। उद्यद्धासः कदाचित् कुहचिदपि रुधन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् अयि कुरु करुणा लोकबाह्यश्चरेयम्। भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिः त्वन्मयान् यानमानि। त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदाढ्यं विरागः त्वत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव। नो मुह्यन् क्षुत्रुडाध्यैः भवसरणिभवैः त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः। इष्टानिष्टेषु दुष्टे व्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्वन्नखेन्दो अधिकशिशिरितेनात्मना सञ्चरेयम्। भूतेष्वेषु त्वदैक्य स्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा द्वित्सु भूयादुपेक्षा। अर्चायां वा समर्चा कुतुकमुरुतर श्रद्धया वर्धतां मे। त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम्। आवृत्य त्वत्स्वरूपं क्षितिजलमरुधाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मा बलिविवशगतीन् दुःखजाले क्षिपन्ति। त्वन्माया माभिभूम्नाम् अयि भुवनपते कल्पते त्वत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत् यवदधै विभो सिद्धयोगी प्रवृद्धः। दुःखान्यालोक्य जन्तु श्वलमुदितविवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथादुद्भवद्भक्तिभूमा। माया मेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्दा गोविन्दा।